चित्रों का नाम से हार्दम स्वागत कदली कला निर्मित अद्य अहम कदली मिश्रण निर्माणि अहम अत्र पक्वाद नेन्द्र जातीय कदली कला स्वीकृत आदौ फलानां च निष्कासयामि भर्जनं तलनं स्वेदः पचनं क्वथनं तथा तांदूरं पुटपाकश्च पाकः सप्तविधो मतः इत्युक्ते केवलं पात्रे क्रियमाणः पाकः भर्जनमिति कथ्यते घृते तैले वा क्रियमाणः पाकः तलनमिति कथ्यते बाष्पे क्रियमाणः पाकः स्वेदनमिति कथ्यते केवलं जले क्रियमाणः पाकः पचनमिति कथ्यते नानारसैः युक्तः पाकः क्वथनमिति कथ्यते द्वारबद्धे तप्तयन्त्रे क्रियमाणः पाकः तान्दूरमिति कथ्यते द्रव्यस्य अधः उपरि च अग्निद्वारा क्रियमाणः पाकः पुटपाकः इति कथ्यते एवं पाकाः सप्तविधाः खंडा केन्द्रीय तम दानी
धन्यवादाः, पुनर्मिलामः।